श्रीगणेशाय नमः। अथ श्री गणपत्यथर्वशीर्षं ध्यानम्। ॐ यं नत्वा मुनयः सर्वे निर्विघ्नं यान्ति तत्पदं गणेशोपनिषद्वेद्यं तद्ब्रह्मौवास्मि सर्वगम्। ॐ श्री गणेशाय नमः। हरि ओम। भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवागुंसस्तनो भिर्वसेमहि देवहितं जदायुः। श्रीगणपतये नमः। हरि ओम। नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतं वच मे सत्यं वच मे, अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवचोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् सर्वतो मां पाहि पाहि शमन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तस्तिष्ठति, सर्वं जगदिदं त्वयलयमेष्यति, सर्वं जगदिदं त्वय प्रत्येति। त्वं भूमिरापो अनलो निलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वम् अवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः, त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरो। गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तौ मनुस्वरूपं। गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारश्चान्त्यरूपं, बिन्दुरुत्तररूपं। नादः सन्धानं, संहिता संधिः, सैषा गणेशविद्या गणकऋषिः निच्छ्रितगायत्री छन्दः। श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं च वरदमहस्तैर्बिभ्राणं मूषकध्वजं। रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं, रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं। भक्तानुकम्पिनं देवं जगत्कारणमच्युतम्, आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये। नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। हरि ओम। श्रीगणेशाय नमः। अथ संकष्टनाशन गणेशस्तोत्रम्। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं, भक्तावासं स्मरे नित्यं आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं, तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं, लम्बोदरं पञ्चमं च षष्ठं विकटमेव च, सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टकं, नवमं भालचन्द्रं च दशमं तु विनायकम्, एकादशं गणपतिं द्वादशं तु गजाननं। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः, न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो।
विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपति स्तोत्रं षड्भिर्मासैः फलं लभेत संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्री गणेशाय नमः। इति श्री नारद पुराणे संकष्टनाशनं श्री गणेश स्तोत्रम् भौमाय नमः। अथ ऋणमोचक मंगल स्तोत्रम्। ओम मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्म विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिशमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं च सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्मासु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुरारार्ध भोगमुक्तः जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिर्श्लोकैर्स्तौति च धरासुतः महतीं श्रियमाप्नोति अपरो धनदो युवा। महतीं श्रियमाप्नोति यपरो धनदो युवा। इति श्री ऋणमोचक मंगलस्तोत्रम् श्री भौमाय नमः। ओम हं हनुमते नमः। अथ हनुमत द्वादश नाम स्तोत्रम्। ओम हनुमान अंजनासूनुः वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्ष्योमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। इति हनुमत द्वादश नाम स्तोत्रम्। अथ श्री गणपत्यथर्वशीर्षं ध्यानम्। ओम यं नत्वा मुनयः सर्वे निर्विघ्नं यान्ति तत्पदम् गणेशोपनिषद्वेद्यं तद्ब्रह्मौवास्मि सर्वगम्। ओम श्री गणेशाय नमः। हरि ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैर्तुष्टुवागुंसस्तनो भिर्वसेमहि देवहितं जदायुः। श्रीगणपतये नमः। हरि ओम
नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच मे सत्यं वच मे अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवचोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् सर्वतो मां पाहि पाहि शमन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयलयमेष्यति सर्वं जगदिदं त्वय प्रत्येति त्वं भूमिरापो अनलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरो गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्यान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता संधिः सैसा गणेशविद्या गणकऋषिः निच्छ्रितगायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनाम्बरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः हरिः ॐ श्रीगणेशाय नमः अथ संकष्टनाशन गणेशस्तोत्रम् नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः श्रीगणेशाय नमः इति श्री नारदपुराणे संकष्टनाशनं श्री
गणेशस्तोत्रम्। भौमाय नमः। अथ ऋणमोचक मङ्गलस्तोत्रम्। ॐ मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिशमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं च सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्मासु विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्त्रदुरारार्ध भोगमुक्तः जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिर्श्लोकैर्स्तौति च धरासुतः महतीं श्रियमाप्नोति अपरो धनदो युवा महतीं श्रियमाप्नोति यपरो धनदो युवा इति श्री ऋणमोचक मंगलस्तोत्रम् श्री भौमाय नमः। ओम हं हनुमते नमः। अथ हनुमत द्वादश नाम स्तोत्रम्। ओम हनुमान अंजनासूनुः वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्ष्योमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठेत् नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् इति हनुमत द्वादश नाम स्तोत्रम्। अथ श्री गणपत्यथर्वशीर्षं ध्यानम्। ॐ यं नत्वा मुनयः सर्वे निर्विघ्नं यान्ति तत्पदम् गणेशोपनिषद्वेद्यं तद्ब्रह्मौवास्मि सर्वगम्। ॐ श्री गणेशाय नमः। हरि ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभृजजत्राः स्थिरैरङ्गैर्तुष्टुवागुंसस्तनो भिर्वसेमहि देवहितं जदायुः। श्रीगणपतये नमः। हरि ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच मे सत्यं वच मे अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवचोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् सर्वतो मां पाहि पाहि शमन्तात्
त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयलयमेष्यति सर्वं जगदिदं त्वय प्रत्येति त्वं भूमिरापो अनलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरो गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छ्रितगायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनाम्बरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। हरिः ॐ श्रीगणेशाय नमः। अथ संकष्टनाशन गणेशस्तोत्रम्। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्रीगणेशाय नमः। इति श्री नारदपुराणे संकष्टनाशनं श्री गणेशस्तोत्रम्। भौमाय नमः। अथ ऋणमोचक मंगलस्तोत्रम्। ॐ मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि
नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिशमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं च सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्मासु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुरारार्ध भोगमुक्तः जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिर्श्लोकैर्स्तौति च धरासुतः महतीं श्रियमाप्नोति अपरो धनदो युवा। महतीं श्रियमाप्नोति यपरो धनदो युवा। इति श्री ऋणमोचक मंगलस्तोत्रम् श्रीभौमाय नमः। ओम हं हनुमते नमः। अथ हनुमत द्वादश नाम स्तोत्रम्। ओम हनुमान अंजनासूनुः वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्ष्योमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठेत् नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। इति हनुमत द्वादश नाम स्तोत्रम्। अथ श्री गणपत्यथर्वशीर्षं ध्यानम्। ॐ यं नत्वा मुनयः सर्वे निर्विघ्नं यान्ति तत्पदम् गणेशोपनिषद्वेद्यं तद्ब्रह्मौवास्मि सर्वगम्। ॐ श्री गणेशाय नमः। हरिः ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभृजजत्राः स्थिरैरङ्गैर्तुष्टुवागुंसस्तनो भिरिवसेमहि देवहितं जदायुः। श्रीगणपतये नमः। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं। ऋतं वच मे सत्यं वच मे अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवचोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् सर्वतो मां पाहि पाहि शमन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयलयमेष्यति सर्वं जगदिदं त्वय प्रत्येति। त्वं भूमिरापो अनलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं
त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरो गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैसा गणेशविद्या गणकऋषिः निच्छ्रितगायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनाम्बरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। हरिः ॐ श्रीगणेशाय नमः। अथ संकष्टनाशन गणेशस्तोत्रम्। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्रीगणेशाय नमः। इति श्री नारदपुराणे संकष्टनाशनं श्री गणेशस्तोत्रम् भौमाय नमः। अथ ऋणमोचक मंगलस्तोत्रम्। ॐ मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिशमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं च सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्मासु विनाशय। ऋणरोगादिदारिद्र्यं
ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुरारार्ध भोगमुक्तः जितात्मनः तुष्टो ददासि साम्राज्यं हृष्टो हरसि तत्क्षणात्। विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिर्श्लोकैर्स्तौति च धरासुतः महतीं श्रियमाप्नोति अपरो धनदो युवा। महतीं श्रियमाप्नोति यपरो धनदो युवा। इति श्री ऋणमोचक मंगलस्तोत्रम् श्रीभौमाय नमः। ओम हं हनुमते नमः। अथ हनुमत द्वादश नाम स्तोत्रम्। ओम हनुमान अंजनासूनुः वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्ष्योमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठेत् नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। इति हनुमत द्वादश नाम स्तोत्रम्। अथ श्री गणपत्यथर्वशीर्षं ध्यानम्। ॐ यं नत्वा मुनयः सर्वे निर्विघ्नं यान्ति तत्पदम् गणेशोपनिषद्वेद्यं तद्ब्रह्मौवास्मि सर्वगम्। ॐ श्री गणेशाय नमः। हरिः ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभृजजत्राः स्थिरैरङ्गैर्तुष्टुवागुंसस्तनो भिरिवसेमहि देवहितं जदायुः। श्रीगणपतये नमः। हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं। ऋतं वच मे सत्यं वच मे अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवचोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् सर्वतो मां पाहि पाहि शमन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयलयमेष्यति सर्वं जगदिदं त्वय प्रत्येति। त्वं भूमिरापो अनलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरो गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता संधिः सैषा गणेशविद्या गणकऋषिः निच्छ्रितगायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः।
एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् अभयं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनाम्बरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। हरिः ॐ श्रीगणेशाय नमः। अथ संकष्टनाशन गणेशस्तोत्रम्। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्रीगणेशाय नमः। इति श्री नारदपुराणे संकष्टनाशनं श्री गणेशस्तोत्रम् भौमाय नमः। अथ ऋणमोचक मंगलस्तोत्रम्। ॐ मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिशमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं च सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्मासु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्त्रदुरारार्ध भोगमुक्तः जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिर्श्लोकैर्स्तौति च धरासुतः
महतीं श्रियमाप्नोति अपरो धनदो युवा महतीं श्रियमाप्नोति यपरो धनदो युवा इति श्री ऋणमोचक मंगलस्तोत्रम् श्री भौमाय नमः। ओम हं हनुमते नमः। अथ हनुमत द्वादश नाम स्तोत्रम्। ओम हनुमान अंजनासूनुः वायुपुत्रो महाबलः रामेष्टः फाल्गुनसखः पिङ्गाक्ष्यो मितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् इति हनुमत द्वादश नाम स्तोत्रम्।